ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః వరవరద సర్వజనం మే వశమోనయ స్వాహ. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః శివశక్త్యైకరూపిణ్యై ఓం నమః శివాయ. ఓం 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 శ్రీ గురుభ్యో నమః. మగిలిచర్ల వేణుగోపాల దత్తాత్రేయ నమః. ఓం ఐం ద్రౌబ్రం శ్రీం వేణు దత్తలక్ష్మీదేవ్యై నమః. ఓం హ్రీం రాం హ్రీం రాం విష్ణుశక్తయన కమలవల శ్రీమేరు చక్రమో నమః. ఓం నమో వెంకటేశాయ. దయాశతకం. ప్రపద్యేతం గిరిం ప్రాయ శ్రీనివాసానుకంపయా ఇక్షురసారస్రవంచేవాయన్మూర్త్యా శర్కరాయితం విగాహే తీర్థబహుళాం శీతలాం వరుసంతతిం శ్రీనివాసదయాంబోధి పరివాహ పరంపరాం కృతినః కమలావాస కారుణ్యైకాంతినో భజే దత్తే యత్సూక్తిరూపేణ త్రివేదీ సర్వయోగ్యతాం పరాశరముఖాన్ వందే భగీరథనయే స్థితాన్ కమలాకాంతకారుణ్యా గంగా ప్లావితమద్విధాన్ అశేష విఘ్న శమనామణికేశ్వరమాశ్రయే శ్రీమతః కరుణాంబోధౌ శిక్షాస్రోతాయివోత్థితం సమస్త జననీం వందే చైతన్య సంయదాయినీం శ్రేయసీం శ్రీనివాసస్య కరుణామివ కారూపిణీం వందే వృషగిరీశస్య మహిషీం విశ్వధారిణీం తత్కృపా ప్రతిఘాతానాం క్షమయా వారణం మయా నిశామయతు మాం నీళాయద్భోగపటలైర్ధ్రువం భావితం శ్రీనివాసస్య భక్తదోషేష్వదర్శనం కమప్యనవధిం వందే కరుణావరుణాలయం వృషశైలతటస్థానాం స్వయం వ్యక్తిముపాగతం అకించన నిధిం సూతి మపవర్గత్రివర్గయోః అంజనాద్రీశ్వర దయామభిస్తౌమి నిరంజనాం అనుచర శక్త్యాదిగుణామగ్రేసర బోధ విరచితాలోకాం స్వాధీన వృషగిరీశాం స్వయం ప్రభూతం ప్రణయామి దయాం అపి నిఖిలలోక సుచరితముష్టిం ముష్టింధయ దురితమోచనాదుష్టం సంజీవయతు దయే మాం జనగిరీనాదరంజనీ భవతి భగవతి దయే భవత్యాం వృషగిరినాదే సమాప్లుతే తుంగే అప్రతిఘ మజ్జనానాం హస్తాలంబో మదాగసామృగ్యః కృపణజనకల్పలతికాం కృతాపరాధస్య నిష్క్రియామాద్యాం వృషగిరినాథ దయే త్వాం విదంతి సంసారతారిణీం విబుధాః వృషగిరిగృహమేధి గుణాబోధబలైశ్వర్య వీర్యశక్తిముఖాః దోషా భవేయురేతే యది నామదయే త్వయా వినా భూతాః ఆసృష్టి సంతతానామపరాధానాం నిరోధినీం జగతః పద్మా సహాయ కరుణే ప్రతిసంచర కేళిమాచరసి అచిద విశిష్టాన్ ప్రళయే జంతో నవలోక్య జాత నిర్వేదాకరణ కలేవరయోగం వితరసి వృషశైలనాథ కరుణే త్వం
अनुगुणदशार्पितेन श्रीधरकरुणे समाहितस्नेहाशमयसि तमः प्रज्ञानां शास्त्रमयेन स्थिरप्रदीपेन वृषा वृषाचलपते पादे मुखकान्तिपत्रलच्छाया करुणे सुखयसि विनतां कटाक्षविटपैः करापचेयफलैः नयने वृषाचलेन्दोस्तारा मैत्रीं दधानया करुणे दृष्टस्त्वयैव जनिमानपवर्गमकृष्टः पच्यमनुभवति समयोपनतैस्तव प्रवाहैरनुकम्पे कृतसम्प्लवाधरित्री शरणागतसस्यमालिनीयं वृषशैलेश कृषीवलं ददोधिनोति कलशोदधि सम्पदो भवत्याः करुणे सन्मतिमन्धस्तं संस्कृतायाः अमृतांशमवैमि दिव्यदेहं मृतसञ्जीवनमञ्जनाचलेन्दो जलधेरिव शीततादये त्वं वृषशीलाधिपते स्वभावभूता प्रलयारभटीं नटीं तदीक्षां प्रवसभं ग्राहयसि प्रसक्तिलास्यम् प्रणतप्रतिकूलमूलघाती प्रतिगः कोऽपि वृषाचलेश्वरस्य कलमेयवसापचाय नीत्या करुणे किङ्करतां तवोपयाति अबहिष्कृत निग्रहान्विदन्तः कमलाकान्तगुणान् त्वं स्वतन्त्रताधीन् अविकल्पमनुग्रहं दुहानां भवतीमेव दये भजन्ति सन्ततः कमलानिलयस्त्वया दयालुः करुणे निष्करुणा निरूपणे त्वम् अत एव हि तावकाश्रितानां दुरितानां भवति त्वदेव भीतिः अतिलङ्घितशासनेष्ववीक्ष्यं विष्णुं वृषशैलाधिपतिर्विजृम्भितोष्मा पुनरेव दये क्षमा निदानैर्भवती माद्रियते भवत्यधीनैः करुणे दुरितेषु मामघेषु प्रतिकारान्तर दुर्जयेषु भिन्नः कवचायितया त्वयैव शान्धे विजयस्थानमुपाश्रितो वृषाद्रिम् मयि तिष्ठति दुष्कृतं प्रधानेमितदोषा नितरां विचिन्वति त्वम् अपराधगणैरपूर्णकुक्षिकमलाकान्तदये कथं भवित्री अहमस्मपराधचक्रवर्ती करुणे त्वं च गुणेषु सार्वभौमी विदुषी स्थितिमीदृशीं स्वयं मां वृषशैलेश्वर पादसात्कुरु त्वम् अस्मिन्नक्षत श्वासवृत्तौ वपुषि गमनयोग्ये वासमासादयेयम् वृषगिरिकटकेषु व्यञ्जयत्सु प्रतीतैर्मधुमदनमदये दये त्वां वारिधाराविशेषैः अविदित निजयोगक्षेममात्मानभिज्ञं गुणलवरहितं मां गोप्तु कामादये त्वं परवति चतुरैस्ते विभ्रमैः श्रीनिवासे बहुमतिमनपायां विन्दसि श्रीधरण्योः फलवितरणदक्षं पक्षपातानभिज्ञं प्रगुणमनुविधेयं प्राप्य पद्मासहायं महति गुणसमाजे मानपूर्वं दये त्वं
प्रतिवदसि यदार्हं पाप्मनां मामकानाम् अनुभवितुमघौगं नालमागामि कालः प्रशमयितुमशेषं निष्क्रियाभिर्न स्वयमिति हि दये त्वं स्वीकृत श्रीनिवास शिथिलित भवभीतिश्रेयसे जायसे नः अवतरण विशेषैरात्मलीलापदेशैः अवमतिमनुकम्पे मदचित्ते मन्दचित्तेषु विन्दन् वृषभशिखरिनादस्त्वन्निदेशेन नूनं भजति चरणभाजां भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्यां भवत्याम् स्थिरमनुपदिहार्दं श्रीनिवासो दधानः ललितरुचिषु लक्ष्मीभूमिनीरासु नूनं प्रधयति बहुमानं तत्प्रतिश्चन्दबुद्ध्या वृषगिरिसविदेषु व्याजतो वासभाजां दुरितकलुषितानां दूयमानादये त्वं करणविलयकाले कान्दिशीकस्मृतीनां स्मरयसि बहुलीलं माधवं सावधाना दिशि दिशि गतिविद्भिर्देशिकैर्नीयमाना स्थिरतरमनुकम्पेश्चियानलग्नागुणैश्च्यं परिगतवृषशैलं पारमारोपयन्ति भवजलधिगतानां पोतपात्री भवत्री भवित्री परिमित बल संगात् प्राणिनः किंचना पचाना निगमा विपणि मध्ये नित्यमुक्तानुषक्तं प्रसदनमनुकम्पे प्राप्तवत्यां भवत्यां वृषगिरिहरिनीलं व्यञ्जितं निर्विशन्ते त्वयि बहुमतिहीनः श्रीनिवासानुकम्पे जगति गतिमिहान्यां देवी सम्मन्यते यः स खलु विबुधसिन्धौ सन्निकर्षे वहन्त्यां शमयति मृगतृष्णावीचिकाभिः पिपासाम् आज्ञां चातिं धनुमनुजरानादिराज्यादिकं वा काले दृष्ट्वा कमलवसतेरप्यकिञ्चित्कराणि पद्माकान्तं प्रणिहितवतीं पालने अनन्यसाध्ये साराभिज्ञा जगति कृतिना न संश्रयन्ते दये त्वाम् प्राजापत्प्रत्यच्च प्रभृति विभवं प्रेक्ष्य पर्याय दुःखं जन्माकाङ्क्षन् वृषगिरिवने जग्मुषां तस्तुषां वा आशासाना कतिचन विभो त्वत्परिष्वङ्गधन्यै अङ्गीकारं क्षणमपि दये हार्द तुङ्गैरपाङ्गैः नाभिपद्मस्फुरणसुभगा नव्यनीलोत्पलाभा क्रीडाशैलं कमपि करुणे वृण्वते वेङ्कटाख्यं सीता नित्यं प्रसदनवती श्रद्दधानावगाह्या दिव्या काचिज्जयति महती दीर्घिका तावकीना अस्मिन् दृष्टे तदितरसुखैर्गम्यते गोष्पदत्वम् सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानानन्दसिन्धुं त्वच्छीकारात्तमिह कृतिनः सूरिवृन्दानुभाव्यं नित्यापूर्वं निधिमिव दये निर्विचिन्त्यञ्जनाद्रौ सारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुरासे काले काले जनरसवती कालिके वानुकम्पे व्यक्तोन्मेषा मृगपतिगिरो विश्वमाप्यायमयन्ते शीलोपज्ञं क्षरति भवति शीतलं सद्गुणौघम् भीमे नित्यं भवजलनिधौ मज्जतां मानवानामालम्बार्धम् वृषगिरिपते स्वन्निदेशात् प्रयुक्ते
प्रज्ञासारं प्रकृतिमहता मूलभागेन दुष्टं शाखाभेदैः शुभगमनघं शाश्वतं शास्त्रपाणिम् विद्वच्छेवागतगतकनिकरनिकषैर्वीतपङ्काशयानां पद्माकान्तप्रणयति दये दर्पणं ते स्वशास्त्रं लीलादट्टां वदनवसरे लालयन् विप्रलिप्सां मायाशास्त्राण्यपि शमयितुं तत्प्रपन्नप्रतीपाम् दैवात् प्राप्ते वृषगिरितटं देहिनि त्वन्निदाना स्वामिन् पाहीत्यवश वचने विदन्ति स्वापमन्त्यं देवश्रीमान् दिशति करुणे दृष्टिमिच्छस्त्वं नित्यं त्वदीया मुद्घातेन श्रुतिपरिषदामुत्तरेणाभिमुख्यम् श्रेयस्सूतिं सकृदपि दये सम्मतां यत्सकिञ्चे सीतोदारामलभत जनश्रीनिवासस्य दृष्टिं देवादीनामय नृणतां देववत्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनघैः पूज्यते तत्प्रयुक्तैः दिव्यापाङ्गं दिशसि करुणे येषु सद्देशिकात्मा क्षिप्रं प्राप्ता वृषगिरिपतिं छत्रबन्धादयस्ते विश्वाचार्या विधिशिवमुखास्वाधिकारोपरुद्धा मन्ये माता जडयिव सुते वत्सला मादृशे त्वम् अतिकृपणोऽपि जन्तुरधिगम्य दये भवति अशिधिल धर्मसेतु पदवीं रुचिरामचिरात् अमितमहोर्मिजालमतिलञ्ज भवाम्बुनिधिं भवति वृषाचले च पदपत्तन नित्यधनी अभिमुखभावसम्पदभिभुवसम्भविनां भविनां क्वचिदुपलक्षिता क्वचिदभङ्गुरगूढगतिः विमलरसावहा वृषगिरीशदये भवते सपदि सरस्वती वशमयत्यगमप्रतिघम् अपि करुणे जनस्य तरुणेन्दुविभूषणतामपि कर्मलासन्वत्वमपि धाम वृषाद्रिपतेः तरतमतावसेन तनुतेन नुते विततिः परहितवर्णना परिपचेलिमे परिपचेलिमकेलिमती द्रुतभवनादये त्रिविधगत्यनुकूलतरा वृषगिरिनादपादपरिरम्भवती भवति अविदितवैभवापि सुरसिन्धुरिवातनुते सकृदवगाहमानममपताप ममपतापम पापमपि निगमसमाश्रिता निखिललोकसमृद्धिकरे भजदघकूलमुद्वहगतिः परितप्तहिता प्रकटितहंसमत्सकमत्मथ्यकमठाद्यवतार शता विबुधसरिश्रेयं वृषगिरीशदये वहसि जगतिमिदं पचात्वदितरा तुदये तरला फलनिर्यमोऽग्निता भवति सन्तपनाय पुनः त्वमिह निरङ्कुशप्रशकनादिविभूतिमते वितरसि देहिनां निरवधिं वृषशैलनिधिं सकरुणलौकिकप्रभुपरिग्रहनिग्रहयोः नियतिमुपादिचक्रपरिवृत्तिपरम्परया वृषभमहीधरेश करुणे वितरङ्गयतां श्रुतिमितसम्पदे सम्पदि त्वयि कथं भविता विषयः वृषगिरिकृष्णमेघजनितां जनितापहारां
त्वदभिमतिं सुवृष्टिमुपजीव्य निवृत्ततृष्णतृषः बहुषु जलाशयेषु बहुमानमपोष्य दये न जगति सत्पदं जगति चातकवत्कृतिनः त्वदुदयतूलिकाभिरमुना वृषशैलदुषा स्थिरतरशिल्पिनैव परिकल्पितचित्रधियः यतिपतियामुना प्रभृतय प्रधयन्ति दये जगति हितं न त्वयि भरन्यसनादधिकम् मृदुहृदये दये मृदितकामहिते महिते ऋतैर्विबुधे बुधेषु विततात्मधुरे मधुरे वृषगिरिसार्वभौमदयिते मयिते महति भौकनिधे निधेहि भवमूलहरां लहरीम् अपूपारैरेकोदकसमयवैतं दिगल्धुवै अनिर्वाप्यां क्षिप्रं समठपयितुमविद्याख्यबडवां कृते त्वं तत्तादृक्प्रधिमव प्रधिमवृषपृथ्वीधरपति स्वरूपद्वैगुण्य द्विगुणनिज बिन्दु प्रभवसि विविक्तावेताली विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिता नमन्तस्त्वाम् नारायण शिखरिकूटस्थगरुडे निरुद्धत्वद्रोहान् नृपति सुतनीति नीतिं न जहति अनन्याधीनः सम्भवति परतन्त्रः प्रणमताम् कृते सर्वद्रष्टा न गणयति तेषामपकृतिम् पतिस्त्वत्पाराज्यं प्रधयति वृषक्ष्माधरपति व्यवस्थां वैयात्यादिति विघटयन्ति विहरसि अपां पत्युशत्रून् सहनमुने धर्मनिगलं रूपेकाकस्यैकं हितमिति विहीनस्ति स्मनयनं विलीनस्वातन्त्र्यो वृषगिरिपतिस्त्वद्दिहृतिभिः दिशत्येवं देवो जदितसुगतिं दण्डनगतिं निषादानां नेता कपिकुलपतिः कापि शबरी कुचेलः कुब्जा सा व्रजयुवतयो माल्यकृदिति अमीषां निम्नत्वं वृषगिरिपतेरुन्नतिमपि प्रभूतैः श्रोतोभिः प्रसभमनुकम्पे शमयसि त्वया तुष्टिं भजति परमेष्टि निजपदे वहन्मूर्तिरस्तौ विहरति मृडानी परिबृढः विभत्ते स्वराज्यं वृषशिखरि शृङ्गारि करुणे सुनासीरो देवासुरसमरनासीरसुभटः दये दुग्धो दन्वद्यति युत सुधा सिन्धुन यता स्वदा स्वेषां नित्यं जनितमृतसञ्जीवनदशा स्वदन्ते दान्तेभ्यः श्रुतिवदन कर्पूरगुलिका विवृण्वन्तश्चित्तं वृषशिखरि विश्वम्भरगुणाः जगज्जन्मस्थेम प्रलय रचनाकेलिरसिको विमुक्तैकद्वारं विघटितकवाटं प्रणयिनाम् इति त्वय्या यत्तं द्वितयमुपदीकृत्य करुणे विशुद्धानां वाचां वृषशिखरिनाथस्तुतिपदम् कलिक्षोभो नीलक्षितिकलुष
कूलङ्कषजन जव कूलङ्कषज कूलङ्कषज वैरनुच्छेदै रेतैरवट तट वैषम्यरहितैः प्रवाहैस्ते पद्मा सहचर परिष्कारिणि कृपे विकल्पन्ते अल्पा वृषशिखरिणो निर्घरगुणो खिलं चेतो वृत्ते किमिदमिति विस्मेरभुवनं कृपे सिंहक्ष्मोत्कृत मुख चमत्कारकरणं भरन्यासच्छन्न प्रबलवृजन प्रावृतद्रुपाम् प्रतिप्रस्थानन्ते श्रुतिनगर शृङ्गाटकदुषः त्रिविधचिदचित्सत्त्वसत्तास्तेम प्रवृत्तिनियामिका वृषगिरिविभोरिच्या सात्वं परैरपराहता कृपणभरभृत्किङ्कुरार्पणप्रभूतगुणान्तरा वहसि करुणे वैचल्यं मदीक्षण साहसे वृषगिरिपते हृद्या विश्वावतार सहायिनी क्षपितनिखिलावद्या देवी क्षवादिसेविता भुवनजननी पुंसां भोगापवर्गविधायिने वितमसि पदे व्यक्तिं नित्यां बिभत्सिदये स्वयमुदयिन सिद्धाद्या विस्कृताश्च शुभालया विविध विभवव्यूहावासा परं च पदं विभोः वृषगिरिमुखे श्वेतेष्विच्छावधि प्रतिलब्धये दृढविनिहिता निःश्रेणित्वं दये निजपर्वभिः हितमिति जगदृष्ट्या क्लुप्तैरक्लुप्तफलान्तरैः विहितैः अन्यैर्धर्मायितैश्च यदृच्छया परिणत बहुच्छद्वा पद्मा सहायदये स्वयं प्रजिशसि निजाभिप्रेतं नः प्रशाम्यदपत्रपाम् जनान हृदय विहोपच्छन्दैषाम संगदशार्दिने तृषितजनता तेद् नानक्रमक्षपिततैनसां वितरसि दये वीतातङ्का वृषाद्रिपते पदं वृषगिरिसुधा सिन्धौ यन्तोदये निहितस्त्वया भवभयपरितापश्चित्ते भजन्नघवर्षणम् उचितकलुषो मुक्तेरग्रे सरैरभिपूर्यते स्वयमुनपुपनयोपनतैस्त्वात्मानन्दप्रभृत्यनुबन्धभिः अनितरदुषामन्तर्मूलेऽप्यपाय परिलिप्तवे कृतविधनगा विच्छिद्यैषां कृपेयमवश्यताम् प्रपदनफलप्रत्यादेशप्रसङ्गविवर्जितं प्रतिविधिमुपादच्छे सार्धं वृषाद्रिहितैषिणा क्षणविलयिनां शास्त्रार्थानां फलाय निवेशिते पितृसुरगणे निर्वेशात् प्रागपि प्रलयं गते अधिगतवृषक्ष्मा उन्नाधाम कालवशं वदां प्रतिभुवमिह वाच्यत्युस्त्वां कृपे निरुपप्लवाम् त्वदुपसदनादद्यस्वो वा महाप्रलयेऽपि वा
वितरति निजं पादाम्बोजं वृषाचलशेखरः तदिह करुणे तत्तत्क्रीडातरङ्गपरम्परा तरतमतया दुस्तायास्ते दोरत्यजतां विदुः प्रणिहितधियां तत्स्वम्पृक्ते वृषादृशिखामणौ प्रसृमर प्रसीदति भावना दृढमिति दये दत्ता स्वालं विमुक्तिबलाहकं निवृत्तगरुतो निध्यायन्ते स्थिराशय चातकाः कूपे विगतये वेलया कृतसमग्रपोषैत्वया कलिज्वलसदुर्गते अजगति कालमेघायितं वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैर्वृषाद्रिपतिविग्रहैर्यतगताखिलावग्रहैः प्रसूय विविधं जगत्तधिविवृद्धये त्वं दये समीक्षण विचिन्तन प्रभृतिभिः स्वयं तादृशैः विचित्रगुणचित्रितां विविधदोषै दोषवैदेशिकीं वृषाचलपतेस्तनुं विशसिमच्छकूर्मादिकां युगान्तसमयोचितं भजति योगनिद्रारसं वृषक्षितिहृदीश्वरे विहरणक्रमाद्याग्रते उदेर्न चतुरन्नवीकदनवेदिनीं मेदिनीं समुद्धृतवती दये तदभिजुस्तया दंश्रया तटापटलभीषणे बसरभवासाट्टहासोद्भटे पोरत्कृधि हरे स्फोटभ्रुकुटिकेऽपि भद्रे कृते दये वृषगिरेशितुर्धनुजडिम्बदत्तस्तनां सरोजसदृशा समुदिता कृते दृश्यते प्रसक्तमधुना विधिप्रणिहितैः सपर्योदकैः समस्तदुरितच्छिदा निगमगन्धिना त्वं दये स्त्रिजगदञ्जनाद्रीशितु चराचरमतीकरश्चरणपङ्कजेनाङ्कितं परस्वदतपोदनप्रधनसत्कृतोपाकृता हितेश्वरपशुक्षरक्षत शतजकुङ्कुमस्तासकैः वृषाचलदयालुनाननु विहर्तुमालिक्रुधा मालिप्यधा निधाय हृदये दये विगतरक्षितानां हितं कृपे कृतजगद्दिते कृपणजन्तु चिन्तामणि रमा सहचरणं तदा रघु धुरीणयन्त्या त्वया व्यभज्यत तथरित्पते सकृदवेक्षणात् तत्क्षणात् प्रकृष्टबहुपातक प्रशमहेतुना हेतुना कृपे पर्वतस्त्वया वृषगिरीशैतुः क्रीडितं जगद्दितमशेषत्सदितमित्तमवद्याप्यते मदच्छलपरिच्युतप्रणत दुष्कृतप्रेक्षिते हत प्रबलदानवैर्खलधरस्य हेलासतैः प्रभूत विभुदद्विषद्भरण खिन्न विश्वम्बराभरापनयनच्च चलात्वमवतार्य लक्ष्मीधरम् निराकृतवती दये निगमसौददीपश्रिया विपश्चिदविगीतया जगति गीतयान्धतमः वृषाद्रिह
वृषाद्रिहयसादिनः प्रबलदोर्मरुत्प्रेङ्कितत्रिषा कुटितटिद्गुडस्तदवक्षेक संस्कारवान् करिष्यति दये कलिप्रबलघर्मनिर्मूलनम् को नः कृतयुगाङ्कुरं भुवि कृपाणधाराधरः विश्वोपकारमिति नाम सदा दुःखानां मध्यापि देवि भवतीमवधीरयन्तं नाभि निवेशय वृषाद्रिपतौ दये त्वं न्यस्तस्वरक्षणभरं त्वयि मां त्वयैव नैसर्गिकेन तरसा करुणे नियुक्ता निम्नेतरेऽपि मयि ते विततेर्यदि स्यात् विस्मापयेद्वृषगिरीशरमप्यपवार्या वेलातिलङ्घनदशेव महाम्बुरासेः विज्ञातशासनगतिर्विपरीतवृत्त्या वृत्त्यादिभिः परिचितां पदवीं भजामि एवं विधे वृषगिरीशदये मयि त्वं दीने विभो शमयि दण्डधरत्वलीलाम् मासाहसोक्तिघनसुकवञ्चितान्यः पश्यच्छुतेषु विदधाम्यति साहसानि पद्मासहाय करुणेन ऋणचिकित् करुणेन करुणे अरुणचिकित्सिकिं त्वं घोरं कुलिङ्गशकुनेरिव चेष्टितं मे विक्षेपमर्हसि दये विफलायितेऽपि व्याजं विभाव्य वृषशीलपते विहारं सत्वसरिणि स्वयमत्र जन्तौ ग्राहीयसि दृढतरा गुणावाहुरा त्वम् सन्तन्यमानमपराधगणं विचिन्त्य त्रस्यामि हन्त भवतीं च विभावयामि अक्नाय मे वृषगिरीशदये जयीवा माशीविषग्रहणकेलि विभामवस्थाम् औत्सुक्यपूर्वमुपहृत्य महापराधान् मातः प्रसादयितुमिच्छति मे मनः त्वाम् आलिहृत्यान्निरवशेष अलब्धतृप्ते स्थाम्यस्यहो वृषगिरीशधृतादये त्वम् जह्यादृशाचलपति प्रतिघेऽपि न त्वाम् घर्मोपतप्तशिवैव शीतलतामुदन्वान् सा मामरुमरुन्तुदभर हरन्यसनानुवृत्तिः स्वतीक्षणैः कुशदये तव चेदिपद्यै दृष्टेऽपि दुर्बलधियं दमनेऽपि तृप्तं स्नातापि धूलिरसिकं भजनेऽपि भीमं बद्ध्वा गृहाण विषशीलपते दये मां तद्वारणं स्वयमनुग्रहशृङ्खलाभिः नातः परं किमपि मे त्वयि नादनीयं मातर्दये मयि कुरुष्व तदा प्रसादम् बद्धादरो वृषगिरिप्रणयी यथासौ मुक्तानुभूति निषदास्यति मे मुकुन्दः निःसीमवैभवदुषां निषतां गुणानां स्तोतोर्दये वृषगिरीशगुणेश्वरीं त्वां चेतैरेव नूनमवतीरभिनन्दितं मे सत्यापितं तव बलादकुतो भयत्वम्
अद्यापि तद्वृषगिरीशदये भवत्यामारम्भमात्रमनिदं प्रथमस्तुतीनां निर्वहणासहेदाः मन्दस्य साहसमिदं त्वयि वन्दिनोमि प्रायोदये त्वदनुभावमहाम्बुराजौ प्राचेतस प्रभृतयोऽपि परं तटस्थाः तत्रावतेन्न मतल कृशमाप्लुतं मां पद्मापते प्रहसनोचित माद्रियेधाः वेदान्तदेशिकपदे विनिवेद्य बालं देवोदयाजगमेतम् एतदवादयन् मां वैहारिकेण विधिना समये गृहीतं दीनाविशेषमिव वेङ्कटशैलनाथ अनवधिमधिकृत्य श्रीनिवासानुकम्पा अवितधा विषयत्वाद्दिश्यमव्रीडयन्ति विविध कुशलनीवि वेङ्कटेश प्रसूता स्तुतिर्यमनवद्या शोभते सत्त्वभाजाम् शतकमिदमुदारं सम्यगभ्यः समानान् कृशगिरिमधिरुह्य व्यक्तमालोकयन्ते अनितरचरणानामाधिराज्ये विषिञ्चे शमितविमत पक्षास्याङ्गधन्वानुकम्पा विश्वानुग्रहमातरं वृतिसज्जत्स्वर्गापवर्गां सुधा तद्रीचीमिव वेङ्कटेश्वर कविर्भक्त्या दयामन्तुता तद्वासपद्मानामिह वद्यद्विधेय भगवत्सङ्कल्पकल्पध्रुवा जङ्गामारुत भूत भूतनयत साम्पातिकोऽयं क्रमः कामं सन्तुमिदः करन्भितगुणावद्वद्यानि नः कस्यास्मिन् शतके सदम्बुकतके दोषश्रुतिं शाम्यति निष्प्रत्यूह कुशाद्रिनिर्गर जरत्कारच्छलेनोच्छल दीनालम्बन दिव्यदम्पति दया कल्लोलकोलाहलः इति श्रीकवितार्किक सिंहस्य सर्वतन्त्र स्वतन्त्रस्य वेङ्कटनाथस्य वेदान्ताचार्यस्य कृतिषु दयाशतकं सम्पूर्णम्। मम दोषः निवृत्तिरस्तु वेंकटेश्वर अनुग्रह प्रसाद फल सिद्धिरस्तु उच्चारण दोषा निवृत्तिरस्तु अपराधक्षयम् अपराधक्षयम् अपराधक्षयम्। लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु लोका समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। ఈ దయాశతకాన్ని విన్నటువంటి వాళ్లకు ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. ఇది మహోత్తరమైనటువంటి మహిమ కలిగినటువంటి శతకం. ఈ శతకాన్ని విన్నట్టయితేనే చాలు ఆనందం వెల్లివిరుస్తుంది, సుఖ సంతోషాలు వెల్లివిరుస్తాయి. వారి కుటుంబంలో దేదీప్యమానంగా వెంకటేశ్వర స్వామి అనుగ్రహం కలుగుతుంది. తథాస్తు. శుభం భూయాత్.